मंगलाष्टकम् पटिस्तुन्नवारु बालसुब्रह्मण्यं कलवलपल्ली गजाननाय गांगेय सहजाय सदात्मने गौरीप्रियतनूजाय गणेशायास्तु मङ्गलं नागयज्ञोपवीताय न नन्त्यादि गणनाथाय नायकायास्तु मङ्गलम् इभवक्त्राय च इन्द्रादिवन्दिताय चिदात्मने ईशानप्रेमपात्राय च इष्टदायास्तु मङ्गलम् सुमुखाय सुसुण्डाग्रोत्क्षिप्तामृतघटाय च सुरवृन्दनिषेव्याय सुखदायास्तु मङ्गलम् चतुर्भुजाय चन्द्रार्थविलसन्मस्तकाय तारणायास्तु मङ्गलं वक्रतुण्डाय वटवेवण्याय वरदाय च विरूपाक्षसुतायास्तु विघ्ननाशाय मङ्गळम् प्रमोदामोदरूपाय सिद्धिविज्ञानरूपिणे प्रकृष्टपापनाशाय फलदायास्तु मङ्गलं मङ्गलं गणनाथाय मङ्गलं हरसूनवे मङ्गलं विघ्नराजाय विघ्नहर्त्रेस्तु मङ्गलं श्लोकाष्टमिदं पुण्यम् मङ्गलप्रथमादरात् परितव्यं प्रयत्नेन सर्वविघ्ननिवृत्तये